अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः परमात्मने। मान्यः अस्माभिः गते पाठे यद्यत् पठितं तदेकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य स्वर्गवर्गस्य अस्माकं क्रमे तावत् तत्र सप्तविंशः पाठः गतपाठः प्रवृत्तः। तत्र नवगरुडस्य यानि नामानि, तेषु कानिचन नामानि अस्माभिः पठितानि। गरुत्मान्, गरुडस्तार्क्ष्यो, वैनतेयः, खगेश्वरः इति। श्लोकस्य अर्धं भागमेव वयं गते पाठे पठितुं शक्तवन्तः। तत् कुतः इति चेत् मम स्थाने सङ्केतस्य अभावः आसीत्, नेट्वर्क्। यद्यपि अहम् अधुनापि ग्रामे एव अस्मि, परन्तु अद्य तथा नाम झञ्झावातः, वृष्टिः, मेघादिकं सर्वं नास्ति। अतः मन्ये अस्माकमेषा कक्षा अग्रे निर्विघ्नतया प्रवर्तेत। तथापि यदि क्वापि शब्दः न श्रूयेत अवश्यं मध्ये वदन्तु। आम्, भवतां प्रश्नान् अपि वयं पश्चात् स्वीकरिष्यामः। आदौ एतं श्लोकम् उपसंहरेम। एवञ्च अष्टाविंशस्य पाठस्य अस्माकं क्रमे आरम्भः भवति, यत्र गरुडस्य नवसु नामसु नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः एतानि अवशिष्टानि नामानि अस्माभिः अधुना पठनीयानि वर्तन्ते। आम्, तर्हि कथं नागान्तकः इत्यादीनां शब्दानां व्युत्पत्तिरुच्यते? आम्, अत्र पश्यन्तु। नागानाम् अन्तकः, नागान्तकः इतः एव पठनीयमस्ति खलु? अर्धा पङ्क्तिः एव गते पाठे जाता आसीत् खलु? आं महोदय, अन्तका इति आरभ्य आम्, अग्रे। अस्तु अस्तु। तर्हि तत्र नागान्तकः, नागानाम् अन्तकः इति उच्यते खलु? तर्हि षष्ठी विभक्तिः, नाम षष्ठी तत्पुरुषसमासः अत्र कृतः दृश्यते। तत्र अन्तकः इति शब्दः अपि अस्ति। यः विनाशं करोति सः अन्तकः भवति, संहारं करोति। यमराजस्यापि एकं नाम भवति, अन्तकः। अन्तम् अर्थात् विनाशं करोति। शब्दकल्पद्रुमे एका व्युत्पत्तिः उक्ता दृश्यते। अन्तम् अर्थात् विनाशं करोति इति अर्थे अन्त इति शब्दात् अन्तं करोति इत्यर्थे णिच् प्रत्ययः भवति। तत् करोति तदा चष्टे इति एकं गणसूत्रम्। अन्त णिच्, णिचः इ अवशिष्यते, अन्त इ। ततः तत्र अन्ति नाम तत्र अतो लोपः। अन्त इत्यत्र तकारोत्तरवर्तिनः अकारस्य लोपः भवति। अन्त इ, अन्ति इति सनाद्यन्तधातुः सम्पद्यते। तर्हि अन्ति इति सनाद्यन्तधातोः तत्र णुल् प्रत्ययः भवति, णुल् त्रिचौ। तर्हि अन्ति णुल्, णुलः अकादेशः, अन्ति अ, ततः णेरणिटि इत्यनेन णिचः लुक् भवति। अन्त अक,
अन्तक विभक्तिकार्ये कृते अन्तकः एवं तत्र प्रयोगः सिद्धः भवति। नागशब्दः अपि अत्र चर्चितः। न गच्छति इति नागः, न गच्छति इति नगः अर्थात् पर्वतः। तर्हि तत्र नै इति उपपदे सति गम् धातोः डप् प्रत्ययः भवति। हम्म। तत्र ततः टेर्लोपः, गम् इत्यत्र अम् इत्येतस्य लुक् भवति, लोपः भवति। न ग अ ड प्रत्ययस्य अ अवशिष्यते। नयः तु न लोपो नयः इत्यनेन लोपः भवति। अ, अतः नग इति शब्दः पर्वतार्थे सिद्धः भवति। नगे भवः नागः, नगे यः भवति अर्थात् पर्वते यः भवति सः नागः भवति। तर्हि तेषां नागानाम् एषः अन्तकः भवति। कः? अस्माकं गरुडः, यस्य वयं नामानि पठन्तः स्मः। समीचीनम्। अग्रिमं शब्दं पश्यामः। विष्णुरथः। विष्णुवाहनः इति प्रसिद्धः अस्ति खलु गरुडः। विष्णोः रथः इव। हम्म, विष्णोः रथः इव अस्ति, नाम विष्णुः तस्य उपरि उपविश्य गच्छन्ति सर्वत्र। हम्म, पुरुषः व्याघ्रः इव। यथा उपमिदं व्याघ्रादिसामान्या प्रयोगे एवम् उच्यते खलु, पुरुषः व्याघ्रः इव। परन्तु अत्र तु तथा नास्ति। अत्र तु एतत् पश्यामः, कल्पद्रुमकारः कथं विग्रहं करोति इति पश्यामः। विष्णुरथः, हा तेन तु इव इति नोक्तम्। तत्र साक्षात् एव कथयति कल्पद्रुमकारः, विष्णोः रथः तावदेव, इव इति नोक्तं। यद्यपि इव इति योजयितुमपि शक्यते, उपमया केचन प्रयोगाः सिद्धाः भवन्ति। लक्षणोपेताया उपमा, तया उपमाया अपि केचन प्रयोगाः सिद्धाः भवन्ति। नाम विष्णुः तस्य उपरि उपविश्य सर्वत्र गच्छति, भ्रमणं करोति, अतः तस्य रथः इव अस्ति, नाम तस्य वाहनविशेषः अस्ति इति भावः। अतः विष्णोः रथः इति षष्ठी तत्पुरुषतया अत्र समासः कृतः यदि स्यात् तर्हि विष्णोः रथः विष्णोः रथः इति। इवार्थस्तु अत्र उपमापरतया योजनीयः। अस्तु। हाँ, विष्णु शब्दे तु विष्लु व्याप्तौ इति धातुः भवति, ततः नुक् प्रत्ययः भवति। हम्म, ततः विष्णुशब्दः सिद्धः भवति। प्रायः एषः नुक् प्रत्ययः औणादिकः अस्ति, यदा आगमिष्यति तदा पश्यामः अग्रे एव। आम्, तत्र वाचस्पत्यकारः नुक् इति प्रत्ययं वदति। तर्हि विष् नु नुकः नु अवशिष्यते। विष्णु णत्वं भवति, विष्णु विभक्तिकार्ये कृते विष्णुः इति प्रयोगः सिद्धः भवति। आम्, रथः इत्यत्र तु कः धातुः स्यात्? रम् इति स्यात् वा? हा, रम् धातुः अस्ति। रम् धातोः क्थन् प्रत्ययः भवति औणादिकः, तस्य थ अवशिष्यते। धातोः अनुनासिकस्य मकारस्य लोपः भवति। अतः रथ रथ इति सिद्धं भवति। रथः विष्णुः, एतत् शब्दद्वयम् अग्रे पृथक्तया आगमिष्यति। अधुना तु समासकारणात् अत्र उपस्थितौ वर्तेते एतौ शब्दौ। अग्रे यत्र आगमिष्यति तत्र इतोपि सूक्ष्मतया चर्चा भविष्यति। आम्, अग्रिमं नाम किमस्ति? सुपर्णः। ओह्, अस्मिन् विषये किमुच्यते? सुपर्णः कनकमयत्वात्, अर्थात् कनकवर्णात् वर्णत्वाद् वा, अथवा अथवा कनकवर्णत्वाद् वा शोभने पर्णे, पर्णे अर्थात् पक्षौ अस्य। पर्णम् अर्थात् पत्रं, वृक्षादिषु पत्राणि भवन्ति खलु। परन्तु अत्र पर्णशब्दः पक्षार्थे प्रयुक्तः वर्तते। पक्षशब्दस्यापि बहवः अर्थाः। तत्र गरुत् इत्यपि अर्थः, गरुत् नाम तदेव
पंख जिसे हिंदी में बोलते हैं विंग्स प्रायः भाषायाम् उच्यते। तर्हि शोभने पर्णे यस्य अथवा अस्य सः सुपर्णः। शोभनार्थे सु इति शब्दः अत्र प्रयुज्यते, पक्षार्थे पर्णशब्दः प्रयुज्यते। कथं शोभने स्तः कनकमयत्वात्, नाम तस्य कनकः नाम सुवर्णं, तस्य पक्षौ सुवर्णवर्णीयौ भवतः इति। फेदर्स इति वा महोदय? हाँ जी, फेदर्स। फेदर्स किं निमित्तं? फेदर्स पक्षिणां उपरि यः पंख यत् भवति। अच्छा अच्छा अच्छा, हाँ। अपि च विङ्ग्स् किं, विङ्ग् किं भवति? विंग इत्युक्ते इस् दट् डिफरेन्स् इन् विंग विङ्ग्? महोदय, विंग महोदय फेदर यदा यदा एकत्र भवति तत्र विंग अस्ति। विंग मध्ये अन्ये समस्तं विंग अस्ति, परन्तु एकं फेदर अस्ति। अच्छा अच्छा, तो जो पक्षियों के पंख होते हैं उनके लिए इंग्लिश में फेदर शब्द उपयुक्त है क्या? हाँ, नहीं, आम्। नहीं, न महोदय, न विंग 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 इत्युक्ते सम्पूर्ण गरुत् महोदय यः। गरुत् अस्ति, विंग इत्युक्ते गरुत् हाँ, अस्ति। विंग इत्युक्ते सम्पूर्ण विंग अस्ति महोदय। विंग मध्ये फेदर अपि अस्ति, अन्य अपि अंशाम् अस्ति महोदय। अच्छा अच्छा, विंग विंग मतलब कि पूरा का पूरा पंख। हाँ, पूरा हम्म। पंख महोदय, और आम महोदय। तत्र तत्र फेदर फेदर पंख के जो छोटे छोटे अवयव हैं, अवांतर अवयव, वो फेदर है, ऐसा है क्या? आम आम आम। अच्छा अच्छा, अधुना अवगतम्, अधुना अवगतम्। अस्तु अस्तु, उत्तमं। मया भवतां सविधे आङ्ग्लशिक्षणं यदि स्वीक्रियते कियत् सम्यक् स्यात्, अहमपि आङ्ग्लपण्डितः भवेयम्। अस्तु, मन्दं मन्दं पश्यामः। हाँ, सम्यक्, तर्हि भवद्भिः अवगतः अत्रत्यः भावः। अतः अत्र कनकवर्णीयाः पक्षाः, पर्णानि सन्ति यस्य सः सुपर्णः, नाम तद्वत् शोभेते। तद्वत् शोभा अस्ति यस्य पर्णानाम् अर्थात् पक्षाणां, सः सुपर्णः भवति। सम्यक्। हाँ, अत्र हाँ, पर्णशब्दः यद्यपि पृथक्तया अग्रे आगमिष्यति, सामान्यतया पश्यामः तत्र प्रायः पृ धातुः कश्चन स्याद् वा इति भाति। पर्ण अपि एकः धातुः अस्ति, हाँ। पर्णधातुरपि अस्ति, पृ इति धातुः अपि अस्ति, पृपालनपूर्णयोः इति। ततः अच् प्रत्ययं कृत्वा पर्णशब्दः साधितः दृश्यते अन्येषु कोशेषु। अस्तु, अग्रे आगमिष्यति, तत्र पृथक्तया विचारयिष्यामि। सु इति तु प्रादिषु पठितः एकः शब्दः, अव्ययं वा। हाँ, अग्रे अस्ति पन्नगाशानः। पश्यन्तु कीदृशः अस्ति गरुडः। पन्नगान् अश्नाति। पन्नगः नाम सर्पः। अतः तत्र पन्नगान् अश्नाति इति विग्रहे पन्नग उपपदे, पन्नग इति कर्म उपपदे अश भोजने कः धातुः अस्ति? अश् भोजने क्रियादिगणस्थः धातुः। अश्नाति, अश्नीतः, अश्नन्ति, एवं रूपाणि भवन्ति। ल्युः नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः। नन्दिग्रहि पचा, हाँ, नन्द्यादिगणे एषः शब्दः पठ्यते, अतः ल्यु प्रत्ययः भवति। तर्हि पन्नग अश् ल्यु, ल्यु एतस्य यु अवशिष्यते, तस्य अनादेशः। पन्नग अश् अन, पन्नग अशन, सवर्णदीर्घः, पन्नगाशनः। अथवा एतत्तु उपपदसमासत्वेन विग्रहः दृष्टः, पन्नगान् अश्नाति। तद्वत् प्रकृते, हाँ, तद्वत् प्रकृते नाम अन्येन समासेनापि अत्र सिद्धिः भवति। पश्यन्तु, पन्नगाः अशनं यस्य, हम्म, अशनं नाम भक्षणं। के भक्षण भक्षण भक्ष्यपदार्थः तस्य पन्नगाः सन्ति। पन्नगाः नाम सर्पाः इत्यर्थः। तत्र पद्भ्यां गच्छति इति पन्नगः, एवं रीत्या व्युत्पत्तिः उच्यते। हम्म। पन्नग, पन्नगथो मुखम, पन्नग अर्थात अधोमुखम यथा तथा गच्छति। अथवा पद्भ्याम न गच्छति, क्षन्तव्य, पद्भ्याम न गच्छति
इति पन्नगः एवमपि व्युत्पत्तिः क्रियते। नाम तस्य पदानि न भवन्ति, पादाः न भवन्ति, तस्य तु लघु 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 नाम रोमवदेव शरीरे तत्र अत्यन्तं दृग्गोचराः अपि न भवन्ति तस्य पादाः। नाम एकप्रकारेण चर्मणः आलम्बनविशेषेणैव सर्पः अग्रे अग्रे सरति, सरणं करोति, तस् पादाः न भवन्ति। पद्भ्यां न गच्छति इति पन्नगः। तर्हि पद् न अनयोः मेलनेन पन्न इति साध्यते। तर्हि गच्छति गम् धातोः डप् प्रत्यये सति पन्नग इति शब्दः साध्यते। अयमपि शब्दः पृथक्तया अग्रे आगमिष्यति, तत्र विस्तरेण चर्चा भविष्यति। अतः सद्यः तु अत्र एषः भावः ग्राह्यः यत् सर्पाणां भक्षकः पन्नगाशनः गरुडः भवति। एकः प्राणी इतोपि अस्ति यः पन्नगाशनः भवति। पन्नगाशनः तु न भवति, प्रायः पन्नगानां हन्ता भवति नकुलः। नकुलः पन्नगान् सर्पान् खादति वा इति तु मया कदापि न दृष्टं, परन्तु सर्पान् मारयति इति तु लक्षितमस्ति। नकुलः मांसाहारी स्यात् वा इत्यपि मम सन्देहः स्यात्, कदाचित् वक्तुं न शक्यते। परन्तु मानवस्य तु हितैषी भवति नकुलः, सर्पात् मानवान् रक्षति अथवा अन्यांश्च रक्षति। अस्तु भवतु नाम। तर्हि एषः अत्र एतानि नवनामानि अत्र सम्पन्नानि भवन्ति। अधुना भवतां प्रश्नान् पश्यामि। आदौ समयः लप्स्यते तर्हि पश्चात् अग्रे पठिष्यामः। आदौ तत्र समूहे केचन प्रश्नाः सन्ति। हा, गरुत्मान् गरुडस्तार्क्ष्यो वैनतेयः खगेश्वरः नागान्तको विष्णुरथः सुपर्णो पन्नगाशनः। भवता किमुक्तं तत्र? नमस्ते मम तार्क्ष्येति अद्य काश्यपस्य अपत्यमिति भवेत् मन्ये। अच्छा, यत्र भवता एतद् गोलाकारः स्थापितः अस्ति। तृक्ष इति कश्यपस्य पर्यायः चेत् तृक्षस्य गोत्रापत्यम् इत्यनेन तृक्षिणी तार्क्ष्य, बहुत्वे तु तृक्षः, बहुत्वे लुक् भवति। अस्तु, इदानीं तार्क्षस्य अपत्यं तार्क्षण तार्क्षय इत्येव न, तार्क्षय तु कुत्र? तार्क्षयपाठः अस्ति वा? तार्क्षयपाठः तु कुत्रापि नास्ति भोः। अत्र पश्यतु, तार्क्ष्य तार्क्षयाः भवता किम् उच्यमानमस्ति? तार्क्षयाः इति उच्यमानमस्ति। तथा न भवति। तार्क्ष्यस्य इति अपत्यं चेत् तर्हि तार्क्ष्य इत्यत्र षकारात् परतः अकारः कथं लभ्यते, न खलु? अतः तथा प्रयोगः न युज्यते। अपि च अत्र कथयति खलु भवान्, कश्यपस्य अपत्यम्। हा, अस्तु। नाम भवतः न कथं श्रूयते महोदय। श्रूयते वा? हरिः ओम्। इदानीं श्रूयते महोदय। अधुना मध्ये श्रूयते? मध्ये भङ्गं जातम्। मध्ये मध्ये भग्नः जायते। ओ, मध्ये मध्ये भङ्गः जातः वा? प्रायः टेलिग्राम् सङ्गणके पाठः चलति, टेलिग्राम् दूरवाण्यां पश्यन् अस्मि, अतः स्यात् वा न ज्ञायते। अधुना श्रूयते? आम्। हा, हा, तर्हि काश्यपस्य अपत्यम् इति यदि उच्यते, हा अस्तु, कश्यपस्य गोत्रापत्यम् इति वक्तव्यम्। तार्क्ष्यस्य अर्थात् कश्यपस्य अपत्यम्। भवता कथनम् अस्ति? काश्यपस्य अपत्यम् इति भवेत् इति वा? आम् महोदय। महोदय, त्रिक्ष इति यः शब्दस्वरूप अस्ति न महोदय, त्रिक्ष इति शब्दस्वरूप गर्गादिगणे मध्ये अस्ति महोदय। गर्गादिगणे कृते तो महोदय गोत्र अपत्यम् इत्यर्थे एव गोत्रापत्ये एवं गोत्रापत्यार्थे एव भवति। गोत्र आम्, अतः तदर्थं महोदय तार्क्ष्य इति सिद्ध्यति। हा, तर्हि एवं भवति। कदाचित् व्याख्यातारः भावपरतया पुनः महोदय पुनः तार्क्ष्यस्य इति अपत्यं महोदय तार्क्ष्य इति एव भवेत्। तत्र अण् प्रत्ययं योजित्वा यस्य इति सूत्रेण
यकारो उत्तरवर्ती अकारस्य लोपं कृत्वा अण् इति यः अकारः अस्ति तार्क्ष इति अपि पुनः सिद्ध्यति महोदय। न न भवान् तु लिखितवान् तत् तार्क्षस्य तार्क्षः तार्क्ष्यस्य महोदय हाँ, किञ्चित् महोदय हैलैट् करोतु अहं किं किं अत्र अत्र लिखितवान्। पश्यतु अत्र न भवान् यत्र सन्देशं अत्र प्रेषितवान् खलु टेलिग्राम् मध्ये तत्र पश्यतु इदानीं तार्क्षस्य अस्तु तार्क्षस्य काश तार्क्ष्य अण् उपरि भवता लिखितं तार्क्षस्य अधः भवान् लिखति तार्क्ष्य पुनः भवान् लिखति तार्क्षय एतत् तार्क्षय इति न महोदय भवति। ध्वनिनां श्रूयते महोदय। हरिः ओम् श्रूयते वा? तार्क्षयस्य महोदय तार्क्ष्यस्य तार्क्षय इति न भवति खलु। महोदय तार्क्ष्य एव सिद्ध्यति न महोदय सत्यं कृत्वा। चकार नकार भवति। भवति यकारोत्तरवर्ती एव टङ्कनं दोषः अस्ति किन्तु तर्हि तदेव अत्र मया यदुक्तमासीत् तस् गतपाठः भवता श्रुतः खलु। श्रुतं महोदय श्रुतं। तर्हि तार्क्ष्यस्य तृक्षस्य गोत्रापत्यम् इति यदि साक्षात् उच्यते तर्हि गर्गादिभ्यो यञि इत्यनेनैव तार्क्ष्य इति रूपं सिद्धं भवति। पुनः तार्क्ष्यस्य अपत्यम् इत्यर्थे ऋष्यन्दकवृष्णिगुरुभ्यश्च ऋष्य इत्यनेन यदि अण् वक्तव्यः तर्हि अपि अन्ततः तार्क्ष्य इति रूपमेव लभ्यते, रूपे भेदः नास्ति खलु। आं महोदय तदेव मया उक्तम्। तावदेव अतः तार्क्ष्य सिद्ध्यति महोदय। तार्क्ष्य सिद्ध्यति तर्हि बहुवचने अस्तु बहुवचने अपत्यार्थकस्य अणः लुक् न भवति, ञयः एव लुक् भवति इति वा? बहुत्वे तेन तार्क्ष्यः अस्तु चलो बहुत्व से अभी हमारे को उतना लेना देना नहीं, तार्क्ष्य इति एकं साधनीयम् अतः सिद्ध्यति भवतु नाम तार्क्ष्य शब्दात् अपत्यार्थे तर्हि अण् इति भवति। ऋष्यन्दकवृषणगुरुभ्यश्च एषः अण् तर्हि अत इञ इति इञः अपवादः भवितुमर्हति। अस्तु सिद्ध्यति सम्यक् भवतु। अग्रिमं प्रश्नं पश्यामः। महोदय तत्र कश्यपः काश्यपः इति समानार्थकौ किल? न कश्यपस्य अपत्यं काश्यपः। परन्तु वेदे तु कश्यपः काश्यपः इति द्वयोः शब्दयोः उपयोगः अस्ति कुत्रचित् अस्ति इति। उपयोगः अस्ति अतएव मूलः काश्यपः तस्य अग्रे वंशे जातः कश्चन मूलः कश्यपः पुनः कश्यपस्य अपत्यं अस्तु तदेव ऋष्यन्दकवृष्णुकुरुभ्यश्च इत्यनेन अण् क्रियते चेत् काश्यपः इति अपि सिद्ध्यति। यथा वसुदेवस्य अपत्यं वासुदेवः वासुदेवः। अस्तु कश्यपस्य अपत्यं काश्यपः एव। अस्तु एवं खलु महोदय कश्यपस्य कृते अपि महोदय भिन्नसूत्रमस्ति महोदय। कश्यप यथा महोदय अत्र त्रिक्ष इति गर्गादिगणे अस्ति, कश्यप इति विदादिगणे अस्ति महोदय। विदादिगणे अस्ति चेत् तत्र ऐ प्रत्ययं योजयित्वा काश्यपः प्राप्नोति। पुनः काश्यपस्य अपत्यम् अपि काश्यप एव। काश्यपस्य अपत्यं पुनः ऋष्यन्दकवृष्णिगुरुभ्यश्च इत्यनेन वा? आम् महोदय तत्रापि समानरीत्या महोदय भवितुमर्हति, तथा साधयितुं शक्नुमः। तत्र अण् ऐ इत्यत्र स्वरे भेदः। ऐ इत्यत्र ङिदाश्रितः स्वरः भविष्यति, ङिन् इत्यादिर्नित्यम् अण् इत्यत्र सः न भविष्यति तावदेव। षिद् बिदादिभ्यो किम् अस्ति तत् सूत्रं बिदादिभ्यो ञ इति वा? न महोदय तत्र अस्ति अनृष्य अन्वार्थे बिदादिभ्यो ऐ महोदय।
अनृष्य, हाँ अनृष्य, अनृष्य। अनृष्य, 41104 महोदय। हाँ अनृष्यानन्तर्ये बिदादिभ्यो अत्र सम्यक्। अत्र बिदादिगणे मध्ये कश्यप इति ऋषि नाम अस्ति हाँ महोदय। अस्ति अस्ति अस्ति, उर्व कश्यप कुशिक भरद्वाज इति, हाँ। अत्र आम् आम् आम्। काश्यप इति शब्दः सिद्धः भवति, सम्यक् उत्तमम्। काश्यप, तत्र, महोदय ध्वनिः न श्रूयते महोदय। हाँ अधुना श्रूयते वा? अधुना श्रूयते। हाँ अस्ति तत्र वाचस्पत्यकारः, कल्पद्रुमकारः, एतेपि साक्षात् कथयन्ति यद् बिदादित्वात् ऐ इति प्रत्ययः कुत्र, काश्यप इत्यत्र। अस्तु, सः अपि अपत्यार्थकः। सम्यक्, अग्रिमान् प्रश्नान् स्वीकुर्मः, विचारयामः। करोतु। आम् महोदय। हाँ, अग्रे भवता किमुक्तम्, उषापतिः, अत्र उषा इति प्रयोगः प्रभातः इत्यर्थे वा? न खलु, सा काचित् आसीत् खलु, बाणकन्या कापि। महोदय बाणकन्या इत्यस्य अर्थे महोदय दीर्घ उकारः अस्ति महोदय। पश्यतु महोदय, अनिरुद्ध इति शब्दः। अच्छा, तत्र ऊषा इति अस्ति वा? आम् आम्, तत्र उषा इति दत्तं महोदय। एकक्षणं। बाणस्य पुत्री उषा, अ, अनिरुद्धस्य पत्नी उषा, अतः उषापति इति अनिरुद्धस्य अपरं नाम। एकक्षणम् एकक्षणम्, अधुना पश्यामः। हा, अत्र अनिरुद्धः, अनिरुद्धः कौमुदुकी गदा, कुत्र गतम्? अनिरुद्धस्य, अनिरुद्ध उषापतिः, 3 4 5, एषः तु ह्रस्वः अपि अपेक्षितः। द्वे अत्र महोदय अनिरुद्ध, साक्षात् लिखितं न महोदय, उषा बाणस्य पुत्री। तत्र ऊषा दीर्घ बाणस्य उकारं पुत्री स्वीकृत्य। स्यात्, अनिरुद्ध गृहिण्युषा, हा, अनिरुद्धस्य गृहिणी या सा तु उषा, ह्रस्व उकारः तत्र अस्ति। हा, न न न न न न, एतत् यण् क्रियते न न, तर्हि यण् क्रियते चेत् तु ऊ इति आगच्छेत्। तर्हि तु एतेन तु तर्हि ज्ञायते अनिरुद्ध गृहिणी उषा इति अस्ति। परन्तु इतिहासः ज्ञातव्यः। कः इतिहासः? इदानीं यदि भवद्भिः कैश्चित् पुराणं पठितं तर्हि वदन्तु, अहं न जानामि। यदा तु महोदय शब्दार्थ कौस्तुभे अस्ति हा, उषा अप्यूषा हम्म, ननन्दा च ननान्दा च अपि प्रकीर्तिता इति। सम्यक्, अस्तु उषा अस्तु, उषा ऊषा द्वयोः समानमेव। अस्तु अस्तु, सम्यक्, परन्तु परन्तु अनिरुद्धः अनिरुद्धः कृष्णस्य पौत्रः अस्ति आम्, महोदय। कृष्णस्य पौत्रः, तस्य पत्नी आसीत् एषा का, उषा। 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 बाणासुरस्य पुत्री। परन्तु अत्र कश्चन श्लोकः दृश्यते, ऊषा बाणस्य पुत्री, नाम बाणासुरस्य पुत्री। तर्हि सा विवाहात् पूर्वम् उषा स्यात्, विवाहात् परम् उषा जाता वा न ज्ञायते। उ- एवं। दीर्घस्य ऊकारस्य स्थाने ह्रस्व उकारः जातः वा इति तु पुराणं द्रष्टव्यम्, अथवा कदाचित् एवमपि भवितुमर्हति। नामद्वयं, सिनोनिम्स् इति अस्ति, हा समानार्थकः। हा उषा तदेव, उषा द्वयोः आम् समानम् आम्, इति अस्ति। तथा भवितुमर्हति, नाम शब्दद्वयमपि एकस्याः कृते प्रयुज्यमानं स्यात्। तावदेव। तथा चेत् तर्हि तस्मिन् समये अस्माभिः तत्र प्रकृतिप्रत्ययविवेचनं यद्यपि कर्तुं शक्यते, परन्तु साक्षात् व्युत्पत्त्या लब्धः अर्थः सर्वेषु नामसु सङ्गतः भवति इत्यपि नास्ति। यथा उदाहरणाय कदाचित् उषा शब्दस्य प्रातःकालः इति अर्थः स्वीकृतः, तर्हि बाण की जो कन्या है सा तु प्रातःकालः नास्ति खलु। एवं खलु, सा तु एक, नाम पञ्चतत्त्वैः निर्मितः एकः पिण्डविशेषः, तत्र च आत्मा, आत्मतत्त्वं चेतनारूपम् अस्ति। लक्षणया अथवा उपमा द्वारा कदाचित् व्युत्पत्त्यर्थः सङ्गमयितुं शक्यः। यथा हाँ, अनिरुद्ध के जीवन में ये उषा नाम की राक्षस कन्या तथा अस्ति, यथा अस्माकं दिनस्य
आरम्भः नाम मङ्गलवेलायाम् उच्यते खलु। सः मङ्गलवेलः प्रभातकालः, प्रभातकाले उत्थानं करणीयम्, ईश्वरस्य ध्यानं करणीयम्। अतः प्रभातकालं वयम् अमृतकालम्, अमृतवेलाम् इति कथयामः। अतः तादृश अमृतस्वरूपिणी प्रभातकालतुल्या एषा उषा, एवं रीत्यापि सङ्गतिः भवितुमर्हति। साक्षात् प्रातःकालार्थः तु अत्र न स्वीकरणीयः। सम्यक् महोदय। महोदय, अस्तु महोदय। परन्तु उषा इति शब्दः अस्ति वा? उषा इति तु हा, अस्ति, उषा इति उषा शब्दः कुत्र अस्ति, अस्ति अस्ति तत्र? अस्ति, कोशेषु अस्ति, उषा शब्दः अस्ति। दीर्घ दीर्घ उषा अस्ति उषा वा? तु उकारान्तः बहु प्रसिद्धः। बाणराजसुतायाम् उषा शब्दे तत् कथीक्ता नाम तत्र भवती यदि वाचस्पत्यं पश्यति, अस्तु, अत्र पश्यामि कल्पद्रुमं महोदय, अस्तु पश्यति अस्तु। तर्हि उषा इति ह्रस्व उकारयुक्तः युक्तं यन्नाम उषा, तस्मिन्नेव अर्थे उषा इत्यपि अस्ति, दृश्यते। तर्हि उषा तु प्रभातसमयः अस्ति, उषा अपि प्रभातकालः अस्ति वा? तस्मिन् अर्थे तस्मिन् अर्थे भवति, अस्तु अस्तु। अत्र तु अस्तु। हा, अत्र तु अनिरुद्धस्य पत्न्याः कृते न उभयथा अपि दृश्यते इति, उषा अपि दृश्यते, उषा अपि दृश्यते। अत्र तु एषः ह्रस्वम् उकारमेव कुतः स्वीकृतवान् नाम, अन्यथा छन्दः भग्नं भवति। पश्यन्तु, अनुष्टुप् छन्दः अस्ति एतत्। एकं, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्टौ अक्षराणि सन्ति। श्लोके षष्ठं गुरुज्ञेयं, षष्ठं स्वराक्षरम् आ, षा इत्यत्र, उषा षा आ। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं, नाम अनुष्टुपः सर्वेषु अपि पादेषु पञ्चमः वर्णः लघुः भवेत्, ह्रस्वः भवेत्। अतः उ इति पश्यन्तु, उ इति ह्रस्वः अस्ति। अतः चतुरः सः अमरकारः दृष्टवान् स्यात् अवश्यम्, अरे उ इति दीर्घान्तोऽपि पाठः दृश्यते बाणपुत्र्याः कृते, ह्रस्वान्तोऽपि अस्ति, तर्हि अस्तु, दीर्घान्तं त्यजामि, ह्रस्वान्तं स्वीकरोमि, श्लोकः अपि निर्मितः भवति, नाम तु उभयथा अपि अस्ति, अतः स लिखितवान्। एवमपि तत्र दृष्टिः करणीया भवति कदाचित् छन्दोरक्षणदृष्ट्या। अस्तु सम्यक्। महोदय। तत्र अग्- रजनीश महोदयेन दृष्टं तत्र, अस्तु, उषा उषा। अग्रे प्रश्नः अस्ति, पद्मालयः अत्र पररूपसन्धिः कृतः वर्तते वा? हा, यद्यपि पश्यतु, पद्म आलयं यस्याः सा पद्मालय, यद्यपि अत्र आङ् अस्ति, अतः आङ्माङोश्च इत्यनेन पररूपं क्रियते चेदपि तत्र पद्म इत्यत्र विद्यमानस्य, यद्य पद्म इत्यत्र पद्मन् इति नकारान्तः शब्दः भवति, नकारस्य लोपः भवति। पद्म इत्यत्र अकारोत्तरवर्ती अकारः परस्य रूपं गृहीत्वा पररूपेणापि पद्मालय इति शब्दः सिद्धः भवितुमर्हति, परन्तु वस्तुतः अत्र सिद्धान्तः एवं प्रतिपाद्यते, यत्र ओमाङ्गोश्च इति सूत्रस्य प्रवृत्तिसन्दर्भे आङ् आङ्ः साक्षात् दर्शनं वा अथवा श्रवणं न भवति, अवधानेन श्रोतव्यम्। यस्मिन् प्रयोगे आङ्ः एतं विषयम् इदानीं ते एव अवगन्तुं शक्नुवन्ति ये ओमाङ्गोश्च एतस्य सूत्रार्थं जानन्ति। उदाहरणपरिचयः च अस्ति, अकस्सवर्णदीर्घः एतस्य सूत्रार्थं जानन्ति, उदाहरणपरिचयश्च अस्ति। यस्य च एतदपि ज्ञाने अस्ति यत् ओमाङ्गोश्च अकस्सवर्णदीर्घः इत्यनयोः पूर्वशास्त्रं किमस्ति, परशास्त्रं च किमस्ति। ओमाङ्गोश्च इति पूर्वशास्त्रमस्ति, अकस्सवर्णदीर्घः इति परशास्त्रम् अस्ति। हा, तर्हि अहं किं वदन् अस्मि, अवधानेन श्रोतव्यम्। वस्तुतः सत्यं, विद्यालयः, पद्मालयः, देवालयः इत्यादिषु तत्र पररूपेणापि इष्टः प्रयोगः सिद्ध्यति, तथापि अत्र वस्तुतः सवर्णदीर्घः एव न्याय्यः, नाम सवर्णदीर्घः एव करणीयः। कुतः? परत्वात्। परत्वात् नाम
अष्टाध्याय्याम् ओमाङ्गोश्च इति सूत्रापेक्षया परसूत्रमस्ति खलु किम् अकस्सवर्णे दीर्घः। हरि ओम् श्रूयते वा? श्रूयते वा? अकस्सवर्णे दीर्घः। श्रूयते खलु? आं महोदय, हा श्रूयते। हा हा। तर्हि प्रकृते सूत्रद्वयस्यापि प्राप्तौ सत्यां नाम एकप्रकारेण तुल्यबलविरोधः इव जायते। मया कार्यं करणीयं मया कार्यं करणीयम्। प्राप्तौ सत्यां परतः अकसवर्णे दीर्घः इत्यस्यैव तत्र प्रवृत्तिः करणीया, सवर्णदीर्घः एव अत्र न्याय्यः वक्तव्यः। तथा चेत् तर्हि ओमाङ्गोश्च इत्येतस्य आङः सन्दर्भे कुत्र प्रवृत्तिः इति जिज्ञासा जायते। ओमाङ्गोश्च इदानीम् ओम् इत्येतस्य ओमि परतः तत्र पररूपस्य उदाहरणम् उच्यते शिवायोन्नमः अथवा रामायोन्नमः किमपि। यदा तु अपि च आङ्परकत्वस्य तत्र उदाहरणं किमुच्यते शिवेः देवेः अद्योढः कदोढः इत्यादीनि उदाहरणानि तत्र वयं काशिकायां कौमुद्यां च पठामः। भवन्तः अवधानं कुर्वन्तु किमर्थं तत्र देवालयः पद्मालयः शिवालयः एतादृशानि सरलानि उदाहरणानि किमर्थं न प्रदत्तानि ओमाङ्गोश्च इति सूत्रे यत्र साक्षात् आङ्गः श्रवणं स्यात्। किमर्थं शिवेहि इति दत्तं? तत्र किं कुर्मः? शिव एहि एहि इत्यत्र आङ् इहि अनयोः गुणसन्धिः भवति। गुणसन्धेः परं तत्र एकारः लभ्यते। एकारः यदा लभ्यते तदा तत्र वयम् अन्तादिवच्च इत्यनेन पूर्वान्तवद्भावेन तत्र आङ्गं समुपस्थाप्य परस्य एव रूपं कुर्मः। तच्च परस्य रूपम् एकारः एव भवति। आङ् तत्र अस्ति चेदपि एकारः एव भवति। एतं विषयम् अन्तादिवच्च इति सूत्रं यः सम्यक् जानाति सः अवगन्तुं शक्नोति। अतः अधुना समाधानं शृण्वन्तः सन्ति भवन्तः, तदा यदि कोऽपि संशयः यदि स्यात् तर्हि एकवारम् ओमाङ्गोश्च इति सूत्रं सम्यक् आलोचनीयं। शिवेः इत्यत्र अत्यन्तं तत्र महान् शास्त्रार्थः भवति। पूर्वान्तवद्भावचर्चा काचित् तत्र भवति। ततः परमेव इदानीं मया उच्यमानं सिद्धान्तमत्र भवन्तः अवगन्तुं शक्नुयुः। तर्हि तत्र वस्तुतः ओमाङ्गोश्च एतस्य आङ्गः विषये तत्रैव प्रवृत्तिः यत्र ओमाङ्गोश्च इत्यस्य को अर्थः ओमि आङि चात् परे पररूपम स्यात्। अर्थात अकार से परे जब ओम अथवा आंग होता है तो पररूप होता है। कुत्रापि भवतां कृते काशिकायां वा अन्यत्र वा, प्रायः अहं चिन्तयामि एकक्षणं तथापि एकवारं काशिकामपि पश्यामि। ओमाङ्गोश्च ओम आङि पश्यन्तु ओढा अद्योढः कदोढः तदोढः पश्यन्तु कुत्रापि साक्षात् परतः आङ्गः साक्षात् श्रवणं स्यात् तादृशम् उदाहरणं कुत्रापि न लप्स्यते। ओढः आङ् प्लस् ऊढः ओढः एवं रीत्या एवं तत्र आङ् प्लस् इहि एहि। तर्हि ओमाङ्गोश्च वस्तुतः एतस्य रचना एव तदर्थं वर्तते आङ्गः विषये। यत्र अकारात् परतः आङ् साक्षात् न श्रूयते परन्तु तस्य किमपि गुणादिकं कृत्वा क्वचित् एकादेशरूपेण विलयः जातः भवति। यस्मिन् उदाहरणे यथा तदा प्लस् ओढा तदोढा, ओढा इत्यत्र आङ् प्लस् ऊढा गुणः अस्ति, ओढा इति जायते। यथा आङ् प्लस् इहि एहि। सम्यक्। अतः यत्र पुनः सिद्धान्तम् अन्ततः वदामि, यत्र अकारात् परे आङ् साक्षात् न दृश्यते, एकादेशत्वेन क्वचित् विलयं प्राप्तवान् भवति, तत्र पूर्वान्तवद्भावम् आश्रित्य
आङ् अस्तित्वं प्रकटय्य तत्रापि पररूपत्वेन आङ् रूपं न भवति कदापि। द्रष्टुं तु एकादेशभूतः यः वर्णः तत्र आगतः भवति तदेव पररूपत्वेन आगच्छति। यतः शिव एहि एहि इत्यत्र वयं पूर्वान्तपदभावेन आङ् अस्ति परत इति चिन्तयामः, परन्तु पररूपं तु एकारस्य एव भवति। यत् शिवेहि इति भवति, शिवाहि इति न भवति। एवं तदोढ कदोढ इत्यादिषु ओढः नाम ऊढः, ऊढः अर्थात् विवाहिता, आसमन्तात् सर्वतः सर्वात्मना ऊढः इति ओढः। अद्योढः नाम अद्य विवाहिता, कदोढः नाम कदा विवाहिता, तदोढः नाम तदा विवाहिता इति एतेषाम् उदाहरणानाम् अर्थः। अस्तु, प्रकृतम् आगच्छामि। पुनः सिद्धान्तं वदामि। यत्र आङ् साक्षात् परतः न श्रूयते, परन्तु एकादेशत्वेन एकादेशे देशादिषु यस्य विलयः जातः वर्तते तत्र पूर्वान्तपदभावेन तस्य आश्रयं तस्य अस्तित्वम् आश्रित्य पररूपविधानार्थम् ओमाङ्गोश्चित् यत्र आङ्ग्रहणस्य चारितार्थ्यमस्ति। यत्र तु आङ् साक्षात् परतः श्रूयते, यथा देव आलय, विद्या आलय, पद्म आलय, तत्र तु परत्वात् सवर्णदीर्घः एव न्याय्यः इति अत्र अस्ति कश्चन सिद्धान्तः। मम गुरुभिः येषाम् अधीने मया 12 वर्षाणि व्याकरणम् अध्यगायि नाम अधीतं प्रोफेसर् चन्द्रशेखर भट्ट वर्यैः तत्र इतः प्रायः 10 वर्षेभ्यः पूर्वं सम्भाषणसन्देशः इति संस्कृतभारत्याः काचित् पत्रिका, तत्र एषः विस्तृतः लेखः भाष्यप्रामाण्यं महोदय, पुरस्कृत्य दृष्टवन्तः सन्धिकक्षायां सौम्या भगिनी एषः प्रश्नः पृष्टवती आसीत्। अस्तु अस्तु अस्ति तत्र। तर्हि मम गुरुभिः प्राय 10 वर्षेभ्यः प्राक् सम्भाषणसन्देशः इति इत्याख्या काचित् विश्वप्रसिद्धः पत्रिका, तत्र एषः लेखः साधितः, ससिद्धान्तं प्रतिपादितः अस्ति। अपि च मम गुरूणाम् अस्य लेखस्य च समर्थनं मम परमगुरुभिः नाम गुरूणामपि गुरवः अधुना तेन सन्ति अस्मिन् जगति। बेङ्गलूरुनगरे कर्णाटकीयाः प्रसिद्धाः वृद्धाः विद्वांसः आसन्, श्रीमन्तः रङ्गनाथशर्माणः, ते अधुना न सन्ति। अनेकशास्त्रपण्डिताः, प्राधान्येन वैयाकरणः, तैः च तेषां तस्य लेखस्य समर्थनम् अपि च वीक्षणं स्वयं कृतमासीत्। अतः मया यदुक्तं तद् मदीयं किमपि नास्ति, सर्वं गुरोः एव वचनं मया अत्र उक्तम्। अस्तु, भवतः अग्रिमः प्रश्नः कः? समाहितः स्यात् इति चिन्तयामि। तथा महोदय क्षम्यता महोदय इत्युक्ते ओमाङ्गश्च इति सूत्रम् अकास्वर्णे दीर्घ इति, किन्तु अन्यत्र लब्ध अवकाश अस्ति चेत् अत्र पर सूत्रस्य विधानं भवेत् इति तात्पर्यम्। एवं महोदय? शिवोढः इत्यादिषु शिवेः इत्यादिषु ओमाङ्गोश्च इति लब्धावकाशम् अस्ति। हरीशः दैत्यारिः इत्यादिषु अकसवर्णदीर्घ इति लब्धावकाशम् अस्ति। अत्र अन्यत्र लब्धावकाशयोः युगपत् अत्र पद्मालयः इत्यादिषु प्राप्तिः भवति, तत्र परत्वात् अकसवर्णदीर्घ इत्येव न्याय्यः। अस्तु अस्तु महोदय, भाषापाक इति अपि कश्चन लेखः अस्ति महोदय, मया पुनः तं दृष्ट्वा अपि पुनः वदिष्यामि महोदय। अस्तु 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 अस्तु, आम्, धन्यवादः महोदय। कमल इति व्युत्पत्तिं पुनः वदतु। तत्र किं लक्ष्म्याः एव नामसु वा एतत् कमला शब्दः? अत्र अस्ति खलु, किम् उक्तवान् एषः? कमलं, कमला कमलैवम्। अत्र एतेन स्पष्टतया न मया किमपि उक्तमासीत्। भवान् किम् उक्तमासीत् तत् स्मरति वा? तिष्ठतु पुनः। महोदय कम कम योग क्लच महोदय, क्लच इति प्रत्ययः कुत्र अस्ति महोदय? मया कलच औणादिकः स्यात्, न प्राप्तवान् महोदय। औणादिकः स्यात् महोदय तत्र न अस्ति महोदय। अस्ति अस्ति, अहं वदिष्यामि कलच कथम् महोदय अस्ति इति। मया न कुत्रापि लब्धः।
कथमस्ति इति वदिष्यामि, तिष्ठतु आदौ। काम्यते, काम्यते असौ कमेः वृषादित्व, वृषादित्व, वृषादिः, एकक्षणं, वृषादिः पठनीयं भो, एकक्षणं। तत्र तदेव क्रमेण भवतां कौमुद्याः पाठः न जातः अस्ति खलु, अतः न, तथापि उत्तमं, प्रश्नः तु भवेयुः। कौमुद्याम् एतानि सर्वाणि उत्तराणि लभ्यन्ते, एकक्षणं वदामि। उणादिपाठः, वृषादिभ्यश्च, वृषलः, पललम्, एतानि सर्वाणि कलच् प्रत्ययान्तानि यत्र निपात्यन्ते। सरलः, तरलः, कम्बलः, मुसखण्डले, गणसूत्रं, लाङ्गलम्, गुणलकुडेरपि गुड्मलः, कोमलम्। वृषादिगण, अत्र पश्यतु, कल इत्यपि लिखितमस्ति, एकक्षणम्। अतः अस्तु। इत्युक्ते प्रत्येक कल अस्ति, न तु कलच् न महोदय, कल। कल इति स्यात्, कदाचित् पाठभेदात् कलच् प्रत्ययः अपि स्यात्, तत्र कैश्चित् चित् प्रत्ययः अपि स्वीकृतः स्यात्, तत्र चिदाश्रितं स्वरं ते इच्छन्ति प्रायः, अतः सम्यक्। अग्रे किम् उक्तवान् भवान्, पाञ्चजन्यः इति। अत्र यञ् उत ञ प्रत्ययः विधीयते, द्वयोर्मध्ये कोऽपि भेदः अस्ति वा? न, एकं वार्तिकं मया उक्तमासीत् खलु, पञ्चजनादुपसङ्ख्यानं, तद् न दृष्टवान् वा भवान्? न न, तत् सत्यं महोदय। महोदय, मम मम हम्म, प्रश्न अस्ति, व्याख्याने तु दत्तं महोदय यञ् प्रत्यय, हम्म। किन्तु अष्टाध्यायीं प्रत्यय अस्ति य यः, विपरीत अस्ति महोदय। अत्र पश्यतु, अत्र पञ्चजनादुपसङ्ख्यानं, पञ्चजनाच्च खः, अत्रापि न न कर्मधारः। महोदय, एतत्तु भिन्नम्, एतत्तु भिन्नं महोदय, एतत्तु भिन्नं। तत्र महोदय भिन्न अस्ति। एकक्षणं, पञ्चजन्य, एक निमिषं महोदय, अहं वदामि। पञ्चजनादुपसङ्ख्यानं, तत्र महोदय 4358 सूत्रे तत्र भव, 4358, 4358 तत्र भव इति अधिकारे, 4358। एकक्षणं, तत्र भवः, गम्भीराञ्ञः इत्यत्र। अष्टपञ्चाशतम्। आम्, अत्र पश्यतु, अत्र महोदय अत्र अस्ति अ, बहिर्देव पञ्चजनेभ्यः जनेभ्यश्चेति वक्तव्यम् इति अस्ति खलु। आ, नाम न, न, एषः अत्र ञ अत्र प्रत्यय। महोदय, हम्म। क्षम्यतां महोदय, भवान् वदतु महोदय, क्षम्यताम्। न, आदौ वदतु, शङ्का भवतः अस्ति, भवतः अस्ति। महोदय, मम शङ्का अस्ति, अत्र प्रत्यय अस्ति अर्ध यकार यकार तस् उत्तर अकार, हम्म, किन्तु व्याख्याने विपरीत दत्तं महोदय, हम्म, हम्म। तत्र यञ् दत्तम्। ञञ் दत्तमस्ति वा? वस्तुतः, आम् आम् महोदय, तदर्थमेव। वस्तुतः ञञ్ एतस्य फलं किम् अस्ति जानाति वा? प्रदर्शयामि, पश्यतु। एकं सूत्रमस्ति, यञन्तात्, आदौ यकारः अस्ति चेत्, आदौ यकारः अस्ति यञन्तात्, चेत्, अन्ते यकारः अस्ति चेत्, ञञोश्च, ञञश्च, ञञोश्च, एतादृशानि बहूनि फलानि सन्ति। ञञोश्च इति किं कथयति पश्यतु, बहुषु गोत्रे ञञः अयश्च गोत्रापतति बहुषु वर्तमानस्य लुक् स्यात्। अस्तु, एतत्तु अस्ति तत्। एतत् तु महोदय भौत्वे इति हम्म। प्रयोगः अस्ति न महोदय, वयम् अधीतवन्तः इदानीं। देवाद्यञ गर्गादिभ्यो यञ, अस्तु, केदाराद्यञ च। महोदय, यदि यदि यकार आदि अस्ति, तर्हि हम्म। प्रत्ययस्य यकारस्य लोपः न भवेत् न महोदय, किमपि सूत्रेण। कस्य, ञकारस्य वा? अन्ते आं महोदय, चुटु किं वदति? प्रत्ययस्य चुटु चकार अपि च टकार वर्गीय महोदय। ञकारः च वर्गे आगच्छति खलु। आम् आम्, अन्तिमं यकारः अस्ति, नैव, यकारः अस्ति, य प्रत्ययाद्याः, इति। प्रत्ययाद्याः चवर्गटवर्गाः इत्युच्यते खलु। आं महोदय, तर्हि कः संशयः, चुटु किन्तु इत्यनेन किं? यकार यकार इति अन्तःस्थः महोदय कुत्र अस्ति?
यकार अन्तस्थः नाम कोऽर्थः भवतः प्रश्नस्य नावगतं मया। न महोदय, मम प्रश्नः अस्ति, यदा प्रत्ययस्य आदिमवर्ण यकार अस्ति ञ ञ अन्तःस्थः, ञ यः यकारः, च छ ज झ ञ य, च वर्गपञ्चमं वदति वा भवान्? न न न, चवर् न महोदय, यरलव हा यञ् इति वदति, अस्तु। अन्तःस्थ अन्तर्भूत। हा आम् आम्। हा तदा महोदय, हा यदि प्रत्ययस्य आदिमवर्ण य अस्ति, हा। तस्य लोप किमपि सूत्रेण न भवति न महोदय? यकारस्य वा? आम्, यकारस्य हा न भवति खलु, न भवति। न भवति न। आम्, तदर्थं महोदय अत्र यै इति प्रत्ययः दत्तं न महोदय? हा तर्हि एतेन पश्यतु, अस्माभिः एतत् सूत्रं दृष्टं वा भवता? 4 3 58 किं सूत्रमस्ति एतत्? सूत्रं तु उच्यते महोदय, तत्र भव इत्यस्मिन् अर्थे ञै प्रत्ययः। 1 मिनिट्, 4 3 58। अच्छा, एतदेव दृष्टं भवता, गम्भीराञ्यः इति दृष्टं खलु भवता? अत्र अन्तिमम् उदाहरणं दत्तं न महोदय, पाञ्चजन्यम्। हा तर्हि तदेव अस्तु। अत्र किञ्चित् पाठभेदः द्रष्टव्यः अस्माभिः। कस्य? अमर एतद् रामाश्रमी व्याख्यानस्य पाठभेदः द्रष्टव्यः। कदाचित् एषः ञै इति कथनं भ्रमवशादपि भवितुमर्हति। ञ अर्थात् एवम् एषः प्रत्ययः, यथा भवता उच्यमानमस्ति खलु, ञ अपि च य, एषः एव प्रत्ययः एषः। यतः सूत्रस्य संख्यां तु एषः कण्ठरवेण उद्घोषितवान्। अत्र पश्यतु 4358। तत्र पश्यामः चेत् तत्र ञ इति प्रत्ययः तु नास्ति, तत्र तु ञः इति प्रत्ययः अस्ति। अतः एकवारं भवान् द्वित्रान् पाठान् पश्यतु। अत्र कदाचित् देखो भैया, रामाश्रमीकारः तो यः कोऽपि ग्रन्थकारः मानवः यः अस्ति, सः त्रुटिं कर्तुं न शक्नोति इति नास्ति। केवलः निर्दोषः निर्दुष्टः केवलः ईश्वरः एव अस्ति। तद्विहाय सर्वस्यापि दोषः भवितुमर्हति। परन्तु सत्यम्, अस्माभिः तत्र एवं सूक्ष्मदृष्ट्या स्वाध्यायः क्रियते चेत् अस्माकं विकासः एव उत्तमम्। अतः भवान् द्वित्रान् इतोपि पाठान् पश्यतु रामाश्रमी व्याख्यायाः। महोदय, दोष तो अहं स्वीकरोमि, मम मम मनसि भ्रमः एव अस्ति महोदय। अत्र यदि य इत्यस्य इत्संज्ञा नास्ति, हा, तर्हि अन्तिमरूपे य श्रूयते, किन्तु अत्र ञकार इत्यस्य कारणेन हा, पाञ्चजन्य इत्युक्ते महोदय आदिमवर्णस्य वृद्धिः भवति। हा, किन्तु यदि यदि अष्टाध्यायीं वयं पश्यामः, तत्र यकार अन्ते अस्ति, तस्य हलन्त्यम् इति सूत्रेण लोप जाता। हा। पुनश्च ञ इत्यस्य अपि चुटु इति सूत्रेण लोपः जाता। सत्यम्। य इत्यस्य कथं लोपः? न न, सः ञ इत्येव यकारः वदन्, अपि अस्ति सः खलु। ञ इत्येव वदन् अस्ति खलु। रजनीश जी वदन् अस्ति ञ इत्यत्र ञकारस्य हलन्त्यम् इत्यनेन, ञः इत्यत्र ञकारस्य चुटु इत्यनेन इति खलु भवान् वदन् अस्ति। तावदेव द्वयोः स्थलयोः यकारः अपि च अकारः तु भवति एव। न, अहं मन्ये भगिनी, उत्तरवर्ती अकारः अनुनासिक अस्ति, अतः तस्य कुत्र लोपः अस्ति जातः। अनुनासिका? कुत्र? कुत्र ञः अस्ति? इत्यत्र वा? अत्र वा? स्क्रीन् पश्यतु। अत्र वा? अत्र वदति वा अनुनासिकम्? हाँ महोदय, अत्रापि अरे भैया, अपर नहीं अपर नहीं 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 नहीं, ऐसे कैसे आप अनुनासिक बोल रहे हैं इसको? किस आधार पर? कुत्रचित् पाठः दृष्टः वा भवता? तथा न वक्तव्यम्। अत्र ञः अस्तु महोदय। इत्यत्र, हरि ओम्, ञः इत्यत्र यकारोत्तरवर्ती अकारः अनुनासिकः अस्तु अस्तु, नास्ति। अवगतं महोदय, अवगतं अस्तु महोदय, अस्तु अवगतं अस्तु, चिन्ता नास्ति, चिन्ता नास्ति। अवगतं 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 अरे महोदय, अरे, श्रुतं अवगतं श्रुतं मूलतः श्रुतं श्रुतं। अस्तु अस्तु, धन्यवादः। अवगतं। चिंता नास्ति, एवमेव जब तक संदेह का निवारण न हो तब तक अस्माभिः यत्नः करणीयः। उत्तमम् उत्तमम्। न न, अवगतं भवान् अवगतं भवान् अवगतं। यावद्वा पृच्छतु, अहं सर्वदा तत्र क्लेशः एव नास्ति, उत्साहः एव अस्ति अस्माकं। महोदय, धन्यवादः हाँ जी, महोदय, हाँ महोदय, हाँ, का अस्ति? महोदय, तत्र पूर्वं नै चाचजन्य याकारः खलु, पाञ्चजन्य अधिक ञया प्रत्ययः खलु, तत्र ञकारः गच्छति तावदेव, यकारः तिष्ठति आम् खलु। आम् आम्, अवगतं महोदय। न भवता तु यकारद्वारा अवगतं, स्पष्ट
अहं तु शङ्का अस्तु भवन्तः एव बहवः जानन्ति अहं न न न केवल अत्र परन्तु महोदयस्य कृते शिशुः अस्मि। न तथा न म- ञै वा स्वीकरोतु महोदय ञः वा स्वीकरोतु उभयतापि ञकारस्य लोपः तु भवत्येव मम मूलशङ्का महोदय एतावदेव अत्र अत्र कोऽपि भेदः नास्ति न महोदय। यञ् नो चेत् चुटु इत्यनेन या पञ्चमवर्ण तस्य आदिमवर्ण अस्ति चेत् भेद तो कोऽपि नास्ति न महोदय। न परन्तु परन्तु वस्तुतः यथा अष्टाध्याय्यां पाठः अस्ति प्रत्ययः तथैव स्वीकरणीयः यः तथैव सत्यम् इत्येव प्रत्ययः स्वीकरणीयः ञञ् इति न स्वीकरणीयम् एतद् भवता सम्यक् एव अत्र अवधानं कृतम् अस्ति उत्तमम् उत्तमम् अस्तु अन्यः कोऽपि प्रश्नः मान्यः तर्हि अन्यथा वयं मङ्गलं कुर्मः अस्तु तर्हि महोदय एक महोदय विष्णु रथ इति महोदय यदि व्याख्यानम् उद्घाटयतु तत्र एकः पङ्क्ति दत्ता महोदय तस्य कृते कश्चन विष्णोः रथः इव अत्र महोदय अग्रे किं लिखितं महोदय विष्णु रथः पौरुषं देहो वः रथशब्दस्य पौरुषम् इत्यपि अर्थः देहः इत्यपि अर्थः अस्तु अस्तु महोदय अस्तु महोदय परन्तु परन्तु विष्णोः पौरुषं तु गरुडः भवितुमर्हति देहः गरुडः कथं भवेत् द्रष्टव्यम् अस्तु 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 धन्यवादः समीचीनं तर्हि मङ्गलं कुर्मः यस्य ज्ञानदया सिन्धोरगाधस्य अनघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च एवञ्च मान्याः अस्माकं क्रमे अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमस्य स्वर्गवर्गस्य एषः न श्रूयते। चिन्ता नास्ति अधुना संहारः एव अस्ति 28 एषः पाठः सम्पन्नतां गतः अग्रिमे पाठे अग्रिमं श्लोकमादाय पुनरुपस्थिताः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः नमस्ते महोदय धन्यवादः नमः